सन्मनान प्रजया धनेन त्यागेनैके अमृतत्वमानसुः परेण नाकं निहितं गुहायां विव्राजते दशत्रयो विशन्ति वेदान्त विज्ञान सुनिर्जिदाता पुण्यान योगा पुण्डरीकं पुरमस्तसृष्टिस्तम् तत्राविरक्षं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदासौ स्वरप्रोक्तस्य प्रकृतिहीनस्य यः परस्य महेश्वरः सहस्रशीर्षाशस्रहस्रवाशाङ्गुलम् पुरुष एवेदम् सर्वम् यद्भूतम् यच्च भव्यम् उदाहृतस्वशेषानः यदन्येतादिरोहति एतावानस्य महिमा यागश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् पुरुषः पादोऽस्य देहाभवात्पुनः ततो विश्वम् व्यक्रामत् शासनादशने अपि तस्मात् विराजायत विराजोऽधिपुरुषः सहतोऽत्यरिच्यता पश्चाद्भूमिनो पुरः यत्पुरुषेण हृषा देवाय यज्ञमनन्तोऽस्याश्रियाज्यम् ग्रीष्मयुष्मशरद्धरिः மணி அடிக்கட்டும் மணி அடிச்சுட்டு Wonderful.